శ్రీ వెంకటేశ్వర స్తోత్రం కుంకుమతో లోకపతే విజయీ కమలాకూచూచుకంకుమ నియతలనూ కమలాయోచనలోకపతే విజయీభవేంకటైలపతే షణ్ముఖ పంచముఖ ప్రముఖాఖిల ప్రముఖాఖిలైవే शरणागतवत्सलसारनिधे परिपालय मां मृषशैलपते अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधस्यतैः भरितं त्वरितं मृषशैलपते परया कृपया परिपाहि हरे अधिवेङ्कटशैलमुदारमते जनताभिमताधिकदानरतात् परदेवतया गदितान्निगमैः परं कलये गोपवधू गोपवधूषितकोटिवृतात्मरकोटिसमात् प्रतिपल्लविकाभिमतात् सुखदात् वसुदेवसु तन्न परं कलये अभिरामगुणाकरदा शरधे जगदेकधनुर्धर धीरमते रघुनायकरामरमेश विभो वरदो भवदेवदया जलधे अवनीतनय कमनीयकरं रजनीचरराजतमो रजनी मिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुकधं स्वनुजिं च सुखाय ममोघसरम् अपहाय रघुद्वहमन्यमहं न कदञ्चन कञ्चन जातु भजे विना वेङ्कटेशं ननाथो ननादः सदा वेङ्कटेशं स्मरामि स्मरामि हरे प्रसीद वेङ्कटेशप्रसीदप्रसीदप्रियं वेङ्कटेशप्रयच्छ प्रयच्छ अहं दूरतस्ते पदाम्बोजयुग्म प्रणामेच्छयागत्य सेवां करोमि सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश अज्ञानिना मया दोषा न शेषान् विहितान् हरे क्षमः सत्त्वं क्षमः सत्त्वं शेषशैलशिखामणे